अस्मिन् प्रयोगे दोषः विद्यते। कः दोषः? कथमेवं भवितुमर्हति? षोडशशतके विद्यमानस्य कश्चन पण्डितस्य नाम्ना पञ्चमशतके विद्यमानस्य कश्चन महापण्डितः कथं ज्ञापयितुमर्हति? कालिदासोऽयं महान् वर्तते, अनामिका सार्थवती बभूव इत्युक्त्या एव अस्माभिः अवगन्तुं शक्यते अयमेव प्रथमः अग्रगण्यः इति। एतस्य अनन्तरमेव सर्वेषां गणना कर्तव्या इति। तथापि भवती कथं शेक्स्पियर् सह तुलयति इति अहं न अवगच्छामि। न केवलं भवति, अपि तु बहुकालादारभ्य सर्वे अपि बहुषु विषयेषु एतादृशीं रीतिमेव अनुसरन्ति। एवं बहवो विषयाः सागरान्तर्गतमौक्तिकवद् वर्तते, यथा शून्यस्य आविष्कारः, भारतीय गणितशास्त्रपरम्परा।